नमस्कारः। स्वागतमत्र भवतां सर्वेषाम् अस्मिन् संस्कृतवार्ता प्रसारणे। अहमस्मि सत्यप्रिया। सम्प्रति अद्यतन वार्ताः। केन्द्रेण 2G इत्यमुना द्वितीयवंशीय वायुलहरीणाम् आवंटनेन सम्बद्धं स्वीय निर्णयं समीक्षितुं सर्वोच्च न्यायालये प्रस्तुतां स्वीय याचिकां परावर्तयितुं निर्णीतम्। निर्णयेऽस्मिन् भणितमासीत् यत् शासनेतर समवायेभ्यः प्राकृतिक स्रोतांसि केवलं सघोष विक्रय माध्यमेनैव अनुज्ञेयानि न तु प्रथम सम्प्राप्तिः प्रथमापूर्तेः आधारेण। एतत् प्रकरण सम्बद्धेभ्यः विविध पक्षेभ्यः वितरितपत्रे केन्द्रेण भणितं यत् केवलं सीमित सूचनं विहितम् इति तथ्यं विज्ञाय याचिकाकर्तारः समीक्षण याचिकां न समीहन्ते, अतश्च तैः अस्याः परावर्तनाय प्रार्थ्यते। सर्वोच्च न्यायालयेन एप्रिल मासीये 13 दिने शासनस्य समीक्षण याचिकेयं स्वीकृतासीत्। ईरानदेशात् तैलायातं भूयोऽपि व्यवकलयितुम् अमेरिकीयम् आग्रहं प्रतिकुर्वता भारतेन गतवासरे स्पष्टीकृतं यत् ऊर्जा व्यापार विषयाः अपि अमुना अवधेयाः, यतो हि आघातक्षेत्रे भारतस्य महत्वाधायी सुरक्षाचिन्ताः व्यवहिताः। भारतम् अभ्यागतया अमेरिकीय विदेशमन्त्री पदासीनया हिलरी क्लिंटन महाभागया सह संयुक्त पत्रकार सम्मेलनं सम्बोधयन् विदेश व्यवहार मन्त्री SM कृष्णः प्रावोचत् यत् ईरानदेशात् भारतस्य तैलायाते भूयसी अपचितिः नूनम् अस्य वित्तीय प्रावधिक व्यावसायिक आवश्यकता धृता वर्तते। पाकिस्तानीय भूप्रदेशात् उद्भूयमान आतंकवाद विषयिण्यः भारतस्य चिन्ताः समर्थ्य क्लिंटन महाभागया पाकिस्तानदेशः स्वीय भूभागम् आतंकवादिभ्यः उद्गमस्थलत्वेन प्रयोक्तुं नानुज्ञातं समाकारितः। वित्तमन्त्रिणा प्रणब मुखर्जी महाभागेन गतदिने प्रतिपादितं यत् सद्यस्तनायाम् आर्थिक परिस्थित्यां सकलदेशाभ्यान्तरीणोत्पादनस्य प्रतिशतं द्विमितं यावत् मूल्यशैथिल्यानां परिसीमनं कठिनं प्रतीयते। लोकसभायां वित्तविधेयक विषयिणीं परिचर्चाम् उत्तरयन् असौ आशास्त्वान् यत् प्रत्यक्षकर विधेयकं संसदः वर्षर्तुसत्रे प्रस्तोष्यते। वर्तमान सत्रस्य अवसानात् प्राक् सदने अवैध धन विषयिणी श्वेतपत्रिका प्रस्तोष्यते इति तेन सूचितम्। लोकसभया किञ्चित् संशोधनपूर्वकं वर्तमान वर्षीयं वित्तविधेयकम् अभिसम्मतम्। एयर इंडिया समवायस्य वैमानिकानां कर्मविराम विषये परुषव्यवहारं विदधानेन अस्य व्यवस्थापनमण्डलेन गतवासरे कर्मविरामरताः 10 वैमानिकाः सेवातो निलम्बिताः। प्रायेण 150 संख्याकाः वैमानिकाः स्वनियोगार्थं नोपातिष्ठन्, अतश्च अस्य समवायस्य काश्चन आन्तर्राष्ट्रिकसेवाः गतवासरे निरस्ताः। अमुना विमानसमवायेन वैमानिकानां संघटनस्य अभिमान्यतां निरस्य अस्य कार्यालयः पिधानमापादितः। व्यवस्थापनमण्डलेन इतः पूर्वं कर्मविरामरताः वैमानिकाः स्वनियोगार्थम् उपस्थातुम् उत वा परुषशास्तिम् अधिगन्तुं प्रतिबोधिताः आसन्। नागरोड्डयनमन्त्रिणा कर्मविरामोऽयम् अवैधः प्रतिपादितः। अत्रान्तरे दिल्ली उच्च न्यायालयेन एयर इंडिया इंडियन एयरलाइन्स वैमानिक प्रकरणे स्वीयः अंतरिम निर्णयः शुक्रवासरं यावत् आरक्षितः। इंडियन एयरलाइन्स वैमानिक संगठनेन बोइंग विमानेषु प्रशिक्षण समान विषयान् अधिकृत्य एयर इंडिया समवायेन सह समान प्रतिदेयम् अध्यर्थ्य दिल्ली उच्च न्यायालये आवेदितम् आसीत्। अपरम् एयर इंडिया वैमानिक संगठनम् अपि अमुमेव विषयम् अधिकृत्य कर्मविरामरतमासीत्। भारतेन प्रस्तुतां ऋणदान आयोजनामेकाम् आश्रित्य क्रीतानां 300 संख्याकानां द्विभूमिक बसयानानां प्रथमो गुल्मः गतदिने बांग्लादेशस्य भूमार्ग परिवहन निगमाय समर्पितः। तत्रत्य प्रधानमन्त्रिणा एषां बसयानानां प्रतीकरूपिणी कुञ्जिकैका निगमाध्यक्षाय प्रदत्ता। बांग्लादेश प्रधानमन्त्रिणा शेख हसीना महाभागया भारतं प्रति साधुवादाः व्याहृताः।
रशिया देशे मॉस्को नगरे अनारतं तृतीय दिने शासनं विरुध्य निदर्शनेषु प्रवर्तमानेषु सत्सु तत्रत्य संसदा बाहुमतेन राष्ट्राध्यक्ष प्रधानमन्त्रिणोः परस्परं पदभार परिवर्तनाय अभिसम्मतम्। सम्प्रति द्विमित्री मेदवेदेवः प्रधानमन्त्रित्वेन अभिसम्मतः। सोमवासरे राष्ट्राध्यक्षरूपेण पदभार स्वीकरणानुपदं व्लादिमीर पुतिनः प्रधानमन्त्रिपदाय मेदवेदेवस्य नाम संस्तुतवान्। अत्रान्तरे मॉस्को आरक्षिबलेन व्लादिमीर पुतिनस्य शासनविरोधे निदर्शनपराः नानालोकाः निगृहीताः। अनेन सहैव सम्पन्नतामाप्नोति संस्कृतवार्ता प्रसारणमेतत्। श्वः नूतनाः वार्ताः समुपादाय पुनरागमिष्यामः। भवेत् तावत् शुभं मङ्गलम्।